नमस्कारः प्रतिदिनं श्रूयता मूलं कार्यक्रमे भवतां सर्वेषां स्वागतम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं, संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरं, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरं, हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम, विश्वं शान्ति समन्वितम्। वयं ध्वनिमुद्रणं त्रिवारं वयं शृणुमः। प्रथमवारं केवलं शृणुमः, द्वितीय तृतीय वारं च वयं अनुवदामः। तावत्पर्यन्तं वयं द्वितीयकाण्डस्य चतुर्थवर्गपर्यन्तं वर्गे वयं षण्णवतितम श्लोकपर्यन्तं वयं पठितवन्तः। वर्गस्य नाम अस्ति वनौषधिवर्गः इति। अग्रे पश्यामः। मंगलाचरण आरंभ कुर्म यस्य ज्ञानदया सिंधुर अगाधस्यानघा गुणा सेव्यतामक्षयो धीरा सश्रियै चामृताय च। अद्य वयं सप्त श्लोकान् पश्यामः। अस्य श्लोकस्य पदानि उषणा, आकारान्तः स्त्रीलिङ्गः उषणा शब्दः, पिप्पली इकारान्तः स्त्रीलिङ्गः पिप्पली शब्दः, शौण्डी इकारान्तः स्त्रीलिङ्गः शौण्डी शब्दः, कोला आकारान्तः स्त्रीलिङ्गः कोला शब्दः, करिपिपली ईकारान्तः स्त्रीलिङ्गः करिपिपली शब्दः, कपिवल्ली ईकारान्तः स्त्रीलिङ्गः कपिवल्ली शब्दः, कोलवल्ली ईकारान्तः स्त्रीलिङ्गः कोलवल्ली शब्दः, श्रेयसि ईकारान्तः स्त्रीलिङ्गः श्रेयसी शब्दः, वशिरः अकारान्तः पुल्लिङ्गः वशिर शब्दः। पदोत्पत्तिं पश्यामः। उषणा इति ओषति इत्युक्ते दाहयति इति उषणा इति, तस्य तु दाहः भवति खादनेन इति कृत्वा। उष् धातुतः क्विन् प्रत्ययं योजयित्वा अनन्तरं टाप् अपि योजयित्वा उषणा इति भवति। पिपली पिपर्ति पालयति अस्मान् पालयति इति कृत्वा पिपली। शौण्डी शुण्डायाम् इत्युक्ते मद्यपानगृहम् अस्ति खलु, मद्यपानगृहे अस्य प्रयोगः भवति इति शौण्डी इति अस्य नाम। कोला कुलितम् इत्युक्ते संयुक्तं वर्तते, तत्र तस्य आकृतिं पश्यामः चेत् संयुक्तं भव इति आकृतिः अस्ति तस्य। करिपिपली करी गजः इव बृहती पिपली अस्ति इति कृत्वा करिपिपली, गजपिपली इत्यपि सामान्यतया लोके वयं तस्य नाम भवति। कपिवल्ली कपिः इत्युक्ते गजः इव बृहती वल्ली इति गजपिपली। कोलवल्ली कोलः इत्युक्ते वराहः इव तस्य चर्म प्रायः तथा स्यात् तथा अस्ति इति कृत्वा कोलवल्ली। श्रेयसि इयम् अतिशयेन प्रशस्ता अस्ति इति कृत्वा श्रेयसि। वशिरः देहबलेन वष्टि कामयते इति अत्र वशिरः इति अत्र मुद्रणदोषः अस्ति, देहबलेन इति वष्टातुतः। द्विवारं शृणुमः। चव्यं तु चविकाकाकजिञ्जीकुञ्जेतु कृष्णला वलङ्कषात् क्षुगन्धा
पदानि चव्यम् अकारान्तः नपुंसकलिङ्गः चव्यशब्दः चविका आकारान्तः स्त्रीलिङ्गः चविका शब्दः काकचिञ्चा आकारान्तः स्त्रीलिङ्गः काकचिञ्चा शब्दः गुञ्जा आकारान्तः स्त्रीलिङ्गः गुञ्जा शब्दः कृष्णला आकारान्तः स्त्रीलिङ्गः कृष्णला शब्दः पलङ्कषा आकारान्तः स्त्रीलिङ्गः पलङ्कषा शब्दः इक्षुगन्धा आकारान्तः स्त्रीलिङ्गः इक्षुगन्धा शब्दः श्वधंश्रा आकारान्तः स्त्रीलिङ्गः श्वधंश्रा शब्दः स्वादुकण्टकः अकारान्तः पुल्लिङ्गः स्वादुकण्टकशब्दः अस्य पदोत्पत्तिं शमितम् अत्र पिपली इत्यस्य तस्मिन् विषये किञ्चित् जालपुटात् उद्धृतं गजपिपली एवम् अस्ति तस्य चर्म बृहत् पिपली अस्ति इति कृत्वा गजपिपली इति तर्हि चव्यम् इति चव्यते खाद्यते इति चव्यम् इति चर् धातुतः अन्यत् प्रत्ययं योजयित्वा पुनः चविका अपि चव्यते इति एव किन्तु भिन्नप्रत्ययं तिन् अनन्तरं कन् योजयित्वा चविका इति नाम काकचिञ्चा काकवर्णचिञ्चा इत्युक्ते प्रान्तभागः इत्युक्ते अग्रभागः कृष्णवर्णीयः अस्ति इति कृत्वा तस्य फले तथा अस्ति इति कृत्वा काकचिञ्चा इति गुञ्जा अस्याः पक्वफलगुच्छः गुञ्जति इत्युक्ते तस्य तत्र शब्दं करोति शब्दायते इति कृत्वा गुञ्जा इति कृष्णला कृष्णवर्णं लाति प्राप्नोति इति अत्र काकचिञ्चा अग्रभागः कृष्णवर्णीयः अस्ति इति कृत्वा कृष्णला इति पलङ्कषा अस्याः फलं कषति हिंसयति इति तादृशफलस्य आकारः तादृशम् अस्ति फलमेव तत्र हिंसयति इति इक्षुगन्धा इक्षुवृक्षस्य गन्ध इव गन्धः अस्याः अस्ति इति कृत्वा इक्षुगन्धा श्वधंश्रा शुनकस्य शुनः इत्युक्ते शुनकस्य दंश्रा इव अस्ति इति श्वधंश्रा स्वादुकण्टकः अस्य कण्टकानि स्वादूनि अस्ति इति स्वादुकण्टकः इति अत्र चव्यम् इत्यस्मिन् विषये अगर काकचिञ्चा इति अत्र फलानि सन्ति खलु फलस्य अग्रभागे कृष्णवर्णः अस्ति इति काकचिञ्चा इति गोक्षुरकः अत्र अस्य फलं तु हिंसयति इति गोक्षुरकः अस्ति श्लोकं पश्यामः चव्यं तु चविका काकचिञ्ची कुञ्जे तु कृष्णला पलङ्कषात्तिक्षुगन्धा स्वदंष्ट्रा स्वादुकण्टकः चव्यं तु चविका काकचिञ्ची कुञ्जे तु कृष्णला पलङ्कषात्तिक्षुगन्धा स्वदंष्ट्रा स्वादुकण्टकः अग्रिमश्लोकः गोकण्टको गोक्षुरकः वनशङ्काटयित्यपि विश्वाविषा प्रतिविषा अतिविषोपविषारुणा पदानि गोकण्टकः अकारान्तः पुल्लिङ्गः गोकण्टकशब्दः गोक्षुरकः अकारान्तः पुल्लिङ्गः गोक्षुरकशब्दः वनशृङ्गाटः अकारान्तः पुल्लिङ्गः वनशृङ्गाटशब्दः विश्वा आकारान्तः स्त्रीलिङ्गः विश्वाशब्दः विशा आकारान्तः स्त्रीलिङ्गः विशाशब्दः प्रतिविशा आकारान्तः स्त्रीलिङ्गः प्रतिविशाशब्दः अतिविशा आकारान्तः स्त्रीलिङ्गः अतिविशाशब्दः उपविशा आकारान्तः स्त्रीलिङ्गः उपविशाशब्दः अरुणा आकारान्तः स्त्रीलिङ्गः अरुणाशब्दः पदोत्पत्तिं पश्यामः तर्हि गोक्षुरकः एवम् अस्ति इति उक्तवती खलु तस्मिन्नेव विषये अग्रेपि अस्ति गवां कण्टकः अस्ति तत् तस्य फलानि गवां कण्टकानि भवन्ति इति कृत्वा मार्गे तु गमनमार्गे गवां किम् अस्ति गमनमार्गे कण्टकानि भवन्ति इति कृत्वा गोकण्टकः इति अस्य नाम गोक्षुरकः पुनः यदा गाः गावः चरन्ति तदा तु गाः क्षुरति फलम् इति कृत्वा कण्डूयति इति कृत्वा गोक्षुरकः इति अन्यनाम वनशृङ्गाटः वनस्य एव शृङ्गः एता अस्ति तादृशं बृहत् कण्टकानि अस्मिन् वर्तते इति कृत्वा वनशृङ्गाटक शृङ्गाटः इति तस्य नाम विश्वा विश्वे समस्ते जगति अपि व्याप्ता अस्ति इति कृत्वा
विश्वा विषा देवेष्टि व्याप्नोति इति पुनः विषा इति प्रतिविषा प्रतीपं विषम अस्याः अस्ति इति विषयुक्तं औषधम् अस्ति एतद् प्रतिविषा इति अतिविषा विषम अतिक्रांता अस्ति इति कृत्वा अतिविषा उपविषा विषम उपगता अस्ति इति उपविषा अस्मिन् अंतर्गता अस्ति इति उपविषा अरुण अरुणः वर्णः अस्याः अस्ति इति कृत्वा अरुणा तर्हि एवम् अस्ति तस्य अतिविषा इत्यस्य किमस्ति सस्यस्य आकृतिः अग्रे द्विवारं शृणुमः गोकण्टको भोक्षुरकः मनसं काटयित्यपि विश्वाविषा प्रतिविषा अतिविषोपविषारुणा शृङ्गी महौषधं चाथ क्षीरावी मुद्रिका समे शतमुही बहुसुता अधीरुरुद्धी वरी वरी अस्मिन् श्लोके पदानि शृङ्गी इकारान्तः स्त्रीलिङ्गः शृङ्गी शब्दः महौषधम् अकारान्तः नपुंसकलिङ्गः महौषधशब्दः क्षीवारी इकारान्तः स्त्रीलिङ्गः क्षीवारी शब्दः दुग्धिका अकारान्तः स्त्रीलिङ्गः दुग्धिका शब्दः शतमूली इकारान्तः स्त्रीलिङ्गः शतमूली शब्दः बहुसुता आकारान्तः स्त्रीलिङ्गः बहुसुता शब्दः अभीरुः उकारान्तः स्त्रीलिङ्गः अभीरुशब्दः इन्दीवरी ईकारान्तः स्त्रीलिङ्गः इन्दीवरी शब्दः वरी ईकारान्तः स्त्रीलिङ्गः वरी शब्दः तर्हि अत्र किम् अस्ति शृङ्गी इति शृणाति हिंसयति इति कृत्वा शृङ्गी इति विषेण विषमस्ति इति कृत्वा शृङ्गी इति महौषधं महश्यतद् औषधं च इति महौषधं यद्यपि विषं विषयुक्तम् अस्ति तर्हि किन्तु वैद्यस्य समीपे तु विषमपि औषधं भवति इति कृत्वा महौषधम् इति क्षीवारी क्षीरं दुग्धिका अस्ति क्षीरम् अवति स्रवति इति तस्मात् किमस्ति सस्यतः क्षीरम् आगच्छति इति कृत्वा क्षीवारी इति दुग्धिका दुग्धस्य निर्यासः इत्युक्ते पुनः श्रवणम् अस्मिन् वर्तते इति कृत्वा दुग्धिका शतमूली शतमूलानि अस्याः अग्रे चित्रम् अस्ति अस्य तु मूलानि यत् सस्यमूलम् अस्ति खलु शतं बहवः सन्ति इति कृत्वा बहूनि सन्ति इति कृत्वा शतमूली इति बहुसुता पुनः मूलानि बहवः बहूनि मूलानि सन्ति इति कृत्वा बहवः सुताः अस्याः अस्ति इति बहुसुता इति तथा च अन्यथापि अत्र तु किमस्ति अस्माकं स्वास्थ्याय सन्ततेः विषये तु इदं वयं किं सेवनं कुर्मः चेत् सम्यक् सन्तानसौभाग्यं भवति इत्यपि अग्रे दत्तमस्ति अभीरुः न वीरुः विवाहभयं नास्ति अनेन इति अभीरुः इन्दीवरी इन्दीवर आकारम् इत्युक्ते कमलानि इव पुष्पमस्याः अस्ति इति इन्दीवरी वरी गन्धेन इन्द्रियाणि वृणोति इति वरी इति तर्हि दुग्धिका इत्यस्य चित्रम् अग्रे तु शतवारी इति अत्र पश्यन्तु अत्र मूलानि शतमूलानि सन्ति अनन्तरं बहुसुता इति अपि अस्य नाम शृङ्गी महौषधं चाथ क्षीरावी बुद्धिका समे शतमूली बहुसुता अधीरुरुद्धी वरी वरी अग्रिमः श्लोकः दृश्यप्रोक्ताभिरुपत्री नारायण्यशतावरी अहेरुरथपीतुपुरुः पदानि दृश्यप्रोक्ता
आकारान्तः स्त्रीलिङ्गः ऋष्यप्रोक्ता शब्दः अभिरूपत्री ईकारान्तः स्त्रीलिङ्गः अभिरूपत्री शब्दः नारायणी ईकारान्तः स्त्रीलिङ्गः नारायणी शब्दः शतावरी ईकारान्तः स्त्रीलिङ्गः शतावरी शब्दः अहेरुः उकारान्तः स्त्रीलिङ्गः अहेरुः शब्दः पीतदृः उकारान्तः पुल्लिङ्गः पीतदृः शब्दः कालीयकः अकारान्तः पुल्लिङ्गः कालीयकशब्दः हरिद्रवः अकारान्तः पुल्लिङ्गः हरिद्रवशब्दः तर्हि ऋष्यप्रोक्ता इत्यस्य ऋष्यैः इत्युक्ते ऋषिभिः प्रोक्ता उक्ता अस्ति इति कृत्वा ऋष्यप्रोक्ता अतिख्यातिः अस्ति अस्याः इति अभीरुपत्री विवाहभयं नास्ति अस्याः पत्रैः इति कृत्वा अभीरुपत्री इति नारायणी लक्ष्मीः इव दिव्या अस्ति नारायणस्यम् इति कृत्वा नारायणी शतवारी शतेन इन्द्रियाणि आवृणोति इति तत्र शतमूलेन इन्द्रियाणि आवृणोति इति तादृशं शतवारी इत्युक्ते बहु सम्यक् आवृणोति इन्द्रियाणि समीकरोति अस्माकम् इन्द्रियाणां विषये इति शतवारी इति अहेरुः न हिनोति न गच्छति अत्र तु शतमूलानि सन्ति तर्हि कथं वा गन्तुं शक्नोति सस्यम् इति कृत्वा अहेरुः इति पीतदृः इति दारुहरिद्रा इति तस्मिन् विषये पीतः अपि अस्ति दृः अपि अस्ति अत्र द्रवति इति दृः इति भवति तर्हि किम् अस्ति पीतदृः इति शब्दः कालीयकः कालस्य कृष्णवर्णस्य अयमिति कुत्रचित् तत्र कृष्णवर्णमपि दृश्यते इति कृत्वा कालीयकः इति हरिद्रवः हरिवर्णं सिङ्गलवर्णं द्रवति श्रवति इति हरिद्रवः इति अत्र तु दारुहरिद्रा इति सामान्यनाम अत्र तु दारु अपि अस्ति अनन्तरं हरिद्रा अपि अस्ति इति कृत्वा दारुहरिद्रा इत्यस्य नाम ऋष्यप्रोक्ताभिरुपत्री नारायण्यशतावरी अहेरुरथपीतुद्रुः कालीयकहरिद्रवः दार्वीपचं पचाचारु हरिद्रापर्ध्वमीत्यपि वचोग्रगं भाषग्रन्था दार्वी इकारान्तः स्त्रीलिङ्गः दार्वी शब्दः पचं पचा आकारान्तः स्त्रीलिङ्गः पचं पचा शब्दः दारुहरिद्रा आकारान्तः स्त्रीलिङ्गः दारुहरिद्रा शब्दः पर्जनी ईकारान्तः स्त्रीलिङ्गः पर्जनी शब्दः वचा आकारान्तः स्त्रीलिङ्गः वचा शब्दः उग्रगन्धा आकारान्तः स्त्रीलिङ्गः उग्रगन्धा शब्दः षड् ग्रन्था आकारान्तः स्त्रीलिङ्गः षड् ग्रन्था शब्दः गोलोमी ईकारान्तः स्त्रीलिङ्गः गोलोमी शब्दः शतपर्विका आकारान्तः स्त्रीलिङ्गः शतपर्विका शब्दः दार्वी इत्यस्य रोगं धारयति विदारयति नाशयति इति कृत्वा दार्वी पचं पचा पचम् इत्युक्ते पाकं पचति प्रायः अस्माकं किमस्ति उदरवेदनां निवारयति इति मन्ये पचं पचा इति दारुहरिद्रा दारुः च असौ हरिद्रा च अस्ति इति कृत्वा दारुहरिद्रा पर्जनी परं स्वास्थ्यं जनयति इति पर्जनी अग्रे अग्रिम औषधि अस्ति वचा इति ख्यातेः वाचयति ख्यातेः कारणतः अन्ये जनाः तु अस्य नाम वदन्ति बहुवारं वदन्ति इति कृत्वा वाचयति इति वचा इति शब्दः उग्रगन्धा उग्रः गन्धः अस्याः अस्ति इति उग्रगन्धा षड्ग्रन्थाः ग्रन्थयः इत्युक्ते ग्रन्थिः इत्युक्ते जायिण्ट्स् इति मन्ये तस्य आकारः तथा अस्ति अस्याः अस्ति इति गोलोमी
गोः लोमवत् लोम आकारं आकारं पत्रम् अस्याः अस्ति. अत्र पत्रं पश्यामः चेत् तस्य लोम गो लोमवत् भवति इति गोलोमी. शतपर्विका जनानां शतपर्वाणि ददाति इति अस्याः अस्ति अस्याः कारणतः इति शतपर्विका इति. वचा इत्यस्य त्रिमश्लोकः अद्विवारं श्रुणोति. वचो ग्रगं भाषग्रन्थान् गोलोमी शतपर्विका दार्वी पचं पचादारु हरिद्रा पर्वनीत्यपि वचो ग्रगं भाषग्रन्थान् गोलोमी शतपर्विका. शुक्ला हैमवती वैद्यमातृपुंस्यौ उवाशिका वृषोदरो षत्सिंहास्यः वासको वाजिदन्तकः. पदानि हैमवती ईकारान्तः स्त्रीलिङ्गः हैमवती शब्दः. वैद्यमाता ऋकारान्तः स्त्रीलिङ्गः वैद्यमातृशब्दः. सिंही ईकारान्तः स्त्रीलिङ्गः सिंही शब्दः. वाशिका आकारान्तः स्त्रीलिङ्गः वाशिका शब्दः. वृषः अकारान्तः पुल्लिङ्गः वृषशब्दः. अटरूषः अकारान्तः पुल्लिङ्गः अटरूषशब्दः. सिंहास्यः अकारान्तः पुल्लिङ्गः सिंहास्यशब्दः. वासकः अकारान्तः पुल्लिङ्गः वासकशब्दः. वाजिदन्तकः अकारान्तः पुल्लिङ्गः वाजिदन्तकशब्दः. पदानि हैमवती इति हिमवती जायते. हिमालये अस्य जननं भवति सामान्यतया वयं द्रष्टुं शक्नुमः इति कृत्वा हैमवती इति नाम. वैद्यमाता वैद्यानां माता इव अस्ति इति कृत्वा तादृशी प्रशस्ता अस्ति वैद्यानां लोके इति तत्र वैद्यशास्त्रे इति वैद्यमाता इति. सिंही इत्युक्ते हिनस्ति रोगान् इति हिंस् धातुतः तत्र विपरीतत्वेन सिंही इति नाम जायते हिंस् धातुतः. वाशिका उष्यते इत्युक्ते वश् धातुतः उष्यते इति इत्युक्ते वाञ्छते इति वाशिका इति. वृषः जीवने मधु वर्षति इति वृषः. अटरूषः अटम् इत्युक्ते कासः अस्ति खलु कासरोगः. कासरोगं रोषति नाशयति इति अटरूषः इति. सिंहास्यः सिंहस्य आस्यम् इत्युक्ते मुखम् इव अस्य पुष्पम् अस्ति इति सिंहास्यः. वासकः अस्य पुष्पं सुगन्धेन वासयति इति वासकः. वाजिदन्तकः वाजिनाम् इत्युक्ते अश्वानां दन्तः इव पुष्पम् अस्याः अस्ति इति वाजिदन्तकः. एवम् अस्ति श्वेतमूल वाचा इति एवं तस्य आकारः. अग्रे तु वाशा इत्यस्य एवम् अस्ति. द्विवारम् अधुना शृणुमः. शुक्ला हैमवती वैद्यमातृपुंस्यौ उवाशिका वृषोदरो षत्सिंहास्यः वासको वाजिदन्तकः. शुक्ला हैमवती वैद्यमातृपुंस्यौ उवाशिका वृषोदरो षत्सिंहास्यः अस्तु. तर्हि अस्माकम् अमृताभियानम् इति कार्यक्रमः प्रचलति. तस्मिन् विषये अमृताभियानं डाट् संस्कृतभारती यूसी डाट् आर्ग् गत्वा द्रष्टुं शक्नुमः वयम्. अनन्तरम् अमृताभियानसङ्गत्वेन देशभक्तिगीतानि अपि पाठ्यन्ते. प्रतिमासं नूतनं गीतं पाठ्यते. अग्रे तु अस्य मासस्य विंशतितमे दिनाङ्के प्रातःकाले अत्र पूर्वतटसमये एकादशवादने भाषणमालायाः कार्यक्रमः अस्ति. उपद्रष्टा वेङ्कटरमणमूर्तिमहोदयस्य भाषणं भवति. कृपया सर्वे
अस्माकं youtube.com इति अस्ति खलु संस्कृत भारती यूएसए तत्र गत्वा कृपया तत्र प्रवेष्टुं शक्नुवन्ति श्रोतुं शक्नुवन्ति इति तर्हि मङ्गलश्लोकेन विरमामः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरि ओम् धन्यास्मि।